श्रीमान वेंकटनाथार्य कवितार्किक केसरी वेदांताचार्यवर्यो मे सन्निधत्ताम सदा हृदि श्री कूरत्ताळ्वान अरुलिच्चेद श्री वरदराजस्तवम श्रीवत्सचिन्हमिश्रेभ्यो नमवुक्तिमधीमहे यदुक्तयस्त्रयी कंठे यान्ति मंगलसूत्रताम स्वस्ति हस्ति गिरिमस्तशेखरः संतनोतु मयि संततम् हरिः निस्समाभ्यधिकमभ्यधत्तयम् देवमौपनिषदि सरस्वती स्वस्ति हस्ति गिरिमस्तशेखरः संतनोतु मयि संततम् हरिः निस्समाभ्यधिकमभ्यधत्तयम् देवमौपनिषदि सरस्वती श्रीनिधिम् निधिमपारमर्थिनाम् अर्थितार्थपरिदानदीक्षितम् सर्वभूतसुहृदम् दयानिधिम् देवराजमधिराजमाश्रये श्रीनिधिम् निधिमपारमर्थिनाम् अर्थितार्थपरिदानदीक्षितम् सर्वभूतसुहृदम् दयानिधिम् देवराजमधिराजमाश्रये नित्यमिन्द्रियपथादिगं महो योगिनामपि सुदूरगं धियः अप्यनुश्रवशिरः सुदुर्ग्रहं प्रादुरस्ति करिशैलमस्तके वल्लिकाश्रुतिमतल्लिकामयी येन पल्लवितविश्वशाखया स्वश्रिया करिगिरेरनुक्रियां वष्टिमृष्टवरदं तमाश्रये यं परोक्षमुपदेशतस्त्रयी नेति नेति परपर्युदासतः वक्ति यस्तम परोक्षमीक्षयत् येष तं करिगिरिं समाश्रये येष ईश इति निर्णयं त्रयी भागधेयरहितेषु नो दिशेत् अस्ति धामनि न निर्णयेतकः देवराजमयमीश्वरस्त्विति हैकुदृष्ट्यभिनिविष्टचेतसां निर्विशेष सविशेषताश्रयम् संशयं करिगिरिर्नुदत्यसौ तुङ्गमङ्गलगुणास्पदे हरौ न्यायतर्कमुनिमुख्यभाषितैः शोधितैः सह कथञ्चनत्रयी जोषयेद्हरिमणं हसो जनान् अस्ति धाम सकलं जनं स्वयम् अद्भुतं महदसीमभूमकं किञ्चिदस्ति किल वस्तु निस्थूलम् इत्यघोषि यदिदं तदग्रतः तथ्यमेव करिधाम्नि दृश्यते संवदेत किल यत्प्रमान्तरैः तत्प्रमाणमिति येहि मे निरे तन्मतेऽपि बतमानतां गता अस्ति नाद्य परवस्तुनि त्रयी गुणायत्तं लोके गुणिषु हि मतं मङ्गलपदं विपर्यस्तं हस्तिक्षितिधरपते तत्त्वयि पुनः गुणाः सत्यज्ञानप्रभृतय उतत्वद्गततया शुभीभूयं याता इति हि निरणैष्मश्रुतिवशात् निराबाधं नित्यं निरवधि निरंहोऽनुरुपमं सदा शान्तं शुद्धं प्रतिभटमवद्यस्य सततं परं ब्रह्माम्नातं श्रुतिशिरसि यत्तत्वरदते परं रूपं साक्षात् तदिदमपदं वाङ्मनसयोः प्रशान्तानन्तात्मानुभवज महानन्दमहिम प्रसक्तस्तैमित्यानुकृतवितरङ्गार्णवदशं परं यत्ते रूपं स्वसदृशदरिद्रं वरद तत् त्रयीपि स्प्रक्षन्ती परनिरसने श्राम्यति परं न वक्तुं न श्रोतुं न मणितुमथोपासिशिशुतुं न च द्रष्टुं स्प्रष्टुं तदनु न च भोक्तुं हि सुशकम् परं यद्वस्तोक्तं ननु वरद साक्षात् तदसि भोः कथं विश्वस्मै त्वं करिगिरिपुरस्तिष्ठसैः प्रकृष्टं विज्ञानं बलमतुलमैश्वर्यमखिलं विमर्यादं वीर्यं वरद परमाशक्तिरपि च परं तेजश्चेति प्रवरगुणषट्कं प्रथमजं गुणानां निस्सीम्नां गणन विगुणानां प्रसवभूः गुणैः षड्भिस्त्वेतैः प्रथमतरमूर्तिस्तव बभौ ततस्तिस्रस्तेषां त्रियुगयुगलैरिहि त्रिभिरभुः व्यवस्थाया चैषाणनुवरदसाविष्कृतिवशात्
भवान् सर्वत्रैव त्वगणित महामङ्गलगुणः इयं वैयूहि वै स्थितिरथ किलेच्छा विहृतये विभूतीनां मध्ये सुरनरतिरश्चामवतरन् सजातीयस्तेषामिति तु विभवाख्यामपि भजन् करीषत्वं पूर्णो वरगुणगणैस्तान् स्थगयसि परो वा व्यूहो वा विभवुत वार्चावतरणः भवन्वान्तर्यामी वरवरद यो यो भवसि वै सत्त्वं सन्नैषान्वरगुणगणान् बिभ्रदखिलान् भजद्भ्यो भास्येवं सततमितरेभ्यस्तितरथा दयाक्षान्त्यौदार्यं रधिमसमता सौहृदधृति प्रसाद प्रेमाज्ञाश्रित सुलभताध्यावरगुणाः तथा सौन्दर्याद्यास्तव वरद राजोत्तमगुणाः विषीमानो सङ्ख्याः प्रणतजनभोगं प्रसुवते अनन्याधीनत्वं तव किल जगुर्वैदिकगिरः पराधीनं त्वां तु प्रणत परतन्त्रं मनुमहे उपालम्भोऽयम्भो श्रयति बद सार्वज्ञमपि ते यतो दोषं भक्तेष्विह वरद नैवाकलयसि पाणिपादवदने क्षणशब्दैः अम्बुजान्यपदिशन्वरदत्वं बाहुभिस्त्वति विशालतमालान् अञ्जनं करिगिरेरशिशृङ्गं त्वामुदारभुजमुन्न समायत् कर्णपाशपरिकर्मसदंसम् आयताक्षमभिजातकबोलं पारणीयति वरप्रददृङ्मे नीलमेघनिभन्मञ्जनपुञ्जश्यामकुन्तलमनन्तशयं त्वाम् अब्जपाणिपदमम्बुजनेत्रं नेत्रसात्कुरु करीश सदा मे नीलमेघनिभमञ्जनपुञ्जश्यामकुन्तलमनन्तशयं त्वाम् अब्जपाणिपदमम्बुजनेत्रं नेत्रसात्कुरु करीश सदा मे त्वक्चदृक्च निपिपासति जिह्वा विक्वलाश्रवणवत्परवृत्तौ नासिका त्वयि करीश तथेति प्राप्नुयां कथमिमां स्विदवस्थाम् आधिराज्यमधिकं भुवनानाम् ईशते पिशु नयन् किल मौलिः चूलिकामणिसहस्रमरीचेः हस्तिभूषण भवत्युदयाद्रिः उद्धरत्युपरिभक्तजनानित्यूर्ध्वताश्रयनसूचितशक्तिम् ऊर्ध्वपुण्ड्रतिलकं बहुमानात् किं बिभर्षि वरदस्वललाटे कर्णिका तव करीश किमेषा कर्णभूषणमुतां स विभूषा हंसलं व्यलकभूषणमाहो मानसस्य मम वा परिकर्म पारिजातविटपानभितो या पुष्पसम्पदुदियात्करिनाथ तां विडम्बयति तावकबाहुष्वातता तु कटकाङ्गदलक्ष्मीः मथ्यमान च लफे निल सिन्धु प्रोदिदक्षण दशां गमितौ ते वक्षसि स्फुरित मौक्तिकहारे कौस्तुभश्च कमला च करीश अञ्जनक्षितिभृतो यदि नामोत्पत्यका वरदहे ममयी स्यात् तादृशी तव विभाति तु लक्ष्मीः आम्बरीबत विडम्बित विद्युत् परभागमियात्र वेस्तमिश्रा वरदाद्यत्वयि तन्निशामयामः गमिता तव वक्त्रचित्रभाणोः परभागं ननु कौन्तलीतमिश्रा उभयोरपि पक्षयोस्थितिर्या विषमीभावनिरासदाष्टमीति उपमानजसम्पदे हि सेन्दोः वरदाभूद्भवतो ललाटलक्ष्म्या अलकालिचिकीर्षया किलात्ता सुपरीचिक्षया ललाटपट्टे सुमशीनिकषीकृता भ्रुवौ ते वरदस्यादकृतत्वतस्तु नैवं श्रवसश्च दृशश्च शब्दरूपग्रहणे तेन हि जीववद्व्यवस्था उभयोरखिले क्षणक्षमत्वात् वरदातश्रवणाश्रये दृशौ ते करुणारसवाहि वीक्षणोर्मेः वरदप्रेममयप्रवाहभाजः ततीरवनावलीभ्रुवौ दृक्छलसिन्धोस्तवनाशिके वसेतुः विभवं विवृणोति विस्तृणीते रुचमाविष्कुरुते कृपामपाराम् अभिवर्षति हर्षमार्द्रभावं तनुते ते वरदैष दृष्टिपातः अरुणाधरपल्लवेल सन्ती वरदासोद्विजचन्द्रचन्द्रिका ते अतिविद्रुममस्तनिस्तिलाली रुचमाविष्कुरुते हि पुष्कराक्ष
स्मित निर्जरिता विनिष्पतंती तव वक्षस्थल भूतले विशीर्णा वरद प्रबिभर्ति आर्ह लक्ष्मीम् अपि मुक्तावलिका नदीव तज्जा परिमण्डितरा समण्डलाभिः वरदाघ्रातमभीष्टकोपिकाभिः अनुवर्तितता धनप्रहर्षात् इव फुल्लं हि कपोलयोर्युगं ते मुखमुन्न समायताक्षमुद्यत् स्मितदन्तं रुचिदाधरं नतभ्रु लसदं सविलम्बिकर्णपाशं मयिते निश्चलमस्तु हस्तिनाथ पद्मायाः प्रणयरसात् समासजन्त्याः स्वं बाहुं सुबहुमतो बुधेन तेन काम्नामान्वभवदहो दशां ददात्वे कण्ठस्ते करिगिरिनाथ कम्बुकान्तः सायामाधृतपरिणद्धयोब्धयो वा तादृश्चस्फुटमथवा दिशश्चतस्रः चत्वारो वरदवरप्रदास्त्वदीयाः भासन्ते भुजपरिघास्तमालनीलाः आश्लेषवरद बुधास्तवेन्दिरायाः गोपीनामभिमतरा सबन्धने वा बन्धे वामुदमधिकां यशोदयाहो सम्प्राप्तास्तव नवनीतमोषदोषात् शालीया इव विटपा सपल्लवाग्राः कल्लोला इव जलधे सविद्रुमाग्राः भोगीन्द्रा इव च फनामनीध्ववक्त्राः भासन्ते वरद बुधास्तवारुणाग्राः अम्बोधे स्वयमभिमन्थनं चकर्थ श्रोणीघ्रं पुनरभिभश्च सप्तरात्रं सप्तानां विवलयति स्म कण्ठमुक्ष्णाम् अम्लाना वरद तथा पिपानयस्ते ऋङ्खातो व्रज सदनाङ्गणेषु किं ते गोयष्टिग्रहणवशान्नुगोपगोष्ठ्याम् आलम्बात् अयनयसूत्रतोत्रयोर्वा पाणीनां वरद तवारुणत्वमासीत् सर्वज्ञाः समुचितशक्तयः सदैव त्वत्सेवानियमजुषस्त्वदेकभोगाः हेतीनामधिपतय सदा किमेतान् शोभार्थं वरद बिभर्षि हर्षतो वा किं धातुर्गगनविधानमातृकाभूत् वक्षस्ते वरद वरेण्ययत्र नाम पद्माया मुखमथ कौस्तुभश्च जातौ चन्द्रार्कावुडुनिकरा यते तु हारः अण्डानां त्वदुदरमामणन्ति सन्तः स्थानं तत्वरद कथं नु कार्ष्यमस्य माहात्म्यं स्वत इह येषु नूनमेषां हृद्धि स्यान्महिमकरी नहीतरेषां सौन्दर्यामृतरा रसवाहव्येगज स्यात् आवर्तस्तव किल पद्मनाभनाभिः तत्पद्मं वरद विभाति कान्तिमय्याः लक्ष्म्यायास्ते सकलवपुर्जुषोऽनुसद्म या दामोदर इति नाम दातवासीत् सा दामा किल कि न कारणी बभूव तन्नूनं वरद वलित्रयच्छलेन त्वन्मध्यप्रथमविभूषणी बभूव या दृग्बीजाद्युषित भुवि यद्वस्तु हस्तीश जातं तत्तादृक्षं फलति हि फलं त्वय्यवीक्षामहे तत् यस्मादण्डाद्युषित उदरे तावके जायमानम् पद्मं पद्मानन किल फलत्यण्डषण्डानखण्डान् अज्ञे यज्ञेश्वर किल जने क्वाप्यदर्शं विमर्शं विश्वाधीश कतम इति तन्निर्णयं वर्णयामः व्यावक्रोशी नृषु समुदितायानुपाश्रित्यतेऽपि ब्रह्माद्यास्ते वरदजनितास्तुन्दकन्दारविन्दे मुष्णन् कृष्णप्रयनिजनैजय्यहय्यङ्गवीनम् दाम्ना भूम्ना वरदहि यया त्वं यशोदाकराभ्याम् बद्धो बन्धक्षपणकरणीं तां किलाद्यापि मातुः प्रेम्णा गात्राभरणमुदरा बन्धनाख्यं बिबर्हि सौन्दर्याख्या सरिदुरसि विस्तीर्यमध्यावरुद्धा स्थानाल्पत्वाद्विषमगतिजावर्तगर्दाभणाभिः प्राप्य प्राप्त प्रथिमजघनं विस्तृता हस्तिनाथ श्रोतो भेदं भजति भवतः पाददेशापदेशात् रम्भास्तम्भा करिवरकराकारभासारभाजः वेषाश्लेषा अपिमरकतस्तम्भमुख्यास्तुलाख्याः साम्यं सम्यक् वरदनदधुः सर्वमुर्वोस्त्वदूर्वोः
नैश्वर्यं दधति न तथा यौवनारम्भजृम्भाः याते गात्रे वरदजनिता कान्तिमय्यापगाभूत् तस्या श्रोतोद्वितयमिह यद्यातिपादप्रवादम् तज्जातोर्ध्वभ्रमियुगमिवोद्भानुनी जानुनी ते स्यादुक्ष्णोर्वा ककुतयुगलम् यौवनैश्वर्यनाम्नोः प्रेम्णा घ्रातुम् करिगिरिशिरोधोमुखी भावभाजोः अङ्घ्रिद्वन्द्वाः क्वयगमलयो दण्डकाण्डायमाने अद्रिस्पर्शोद्भवसुखद उत्कण्टके रोमहर्षात् द्रष्टुर्दृष्टिर्वरद किमलम् लङ्घितुम् जङ्घिगेते भक्तानाम् यत्वपुषिदहरम् पण्डितम् पुण्डरीकम् यच्चाम्लानम् वरद सतताध्यासना दासनाब्जम् आम्नायानाम् यदपि च शिरो यश्च मूर्धा शठारे अस्त्यत्रैर्वा किमति सुखदम् तेषु पादाब्जयोस्ते पद्मास्वद्याङ्गुलिशिवरद प्रान्ततः कान्तिसिन्धोः वीची वीथी विभवमुभयीष्वम्भसो लम्भितासु विन्दन्निन्दुः प्रतिफलनजाम् सम्पदम् किम् पदम् ते छाया छत्मा नखविततिताम् लम्भितः शुम्भितः सन् शम्भोरम्भोरुहमुख सखा सन् सहाङ्कः शशाङ्कः कुर्वन् सेवाम् वरद विकलो वृत्तहीनः सुवक्रः त्वत्पादाब्जे प्रियमुख नख छद्मनाश्रित्य नित्यम् सद्वृत्तोऽभूत् सतुदशगुणः पुष्कलो निष्कळङ्कः त्वत्पादाब्जे प्रजाता सुरसरिद भवत् प्राक्चतुर्धा ततस्ता स्वेकाम् धत्ते ध्रुवः सा त्रिभुवनमपुना त्रीन्पथो भावयन्ती तत्रैकाखम् रजन्ती शिवयतु शिवम् सा पुनः सत्पदाभूत् तास्वेकाताम् पुनानावरद सगरज स्वर्ग सर्गम् चकार परिजन परिबर्हा भूषणान्यायुधानि प्रवरगुणगणाश्च ज्ञानशक्त्यादयस्ते परमपदमथाण्डान्यात्मदेहस्तथात्मा वरद सकलमेतत्संश्रुतार्थम् चकर्थ अनाप्तम् ह्याप्तव्यम् न तव किल किञ्चित् वरदते जगज्जन्मस्थेमप्रलयविधयो धीविलसितम् तथापि क्षोधीयस्वरनरकुलेष्वाश्रितजनान् समाश्लेष्टुम् पेष्टुम् तदसुखकृताम् चावतरसि विवेकधियमेकतो ह्यभिनिवेशलेशो हरेत् महत्वभिनिवेशनम् किमु तन्महिम्नस्तव अहो विसदृशे जगत्यवततर्थपार्थादिकम् निजम् जनमुतञ्जयन्वरदतम् समाश्लेषकः संश्लेषे भजताम् त्वरापरवशकालेन संशोध्यतान् आनीय स्वपदे स्वसङ्गमकृतम् सोढुम् विलम्बम् बत अक्षाम्यम् क्षमिनाम् वरवरद सन्नत्रावतीर्णो भवेः किम् नाम त्वमसंसृतेषु वितरन् वेषन् वृणीषेतु तान् वरद यदि न भुव्यवातरिष्यः श्रुतिविहितात्पुदुपासनार्चनाद्याः करणपथ विदूरगे सति त्वयि अविषेकृता निकृता किला भविष्यन् यदपराधसहस्रमजस्रजम् त्वयि शरण्य हिरण्य उपावहत् वरधते न चिरम् त्वमविक्रियः विकृतिमर्भक निर्भजनादघाः त्वामामनन्ति कवयः करुणामृताब्धे ज्ञानक्रिया भजनलभ्यमलभ्यमन्यैः एतेषु केन वरदोत्तरकोसलस्थाः पूर्वम् सदूर्वमभजन्त हिजन्तवस्त्वाम् भवत्सु वात्सल्यवशात् समुत्सुकः प्रकाममत्रावतरेर्वरप्रद भवेच्छ तेषाम् सुलभोऽथ किंविदम् यदङ्गदाम्ना नियतः पुरारुदः नरसिंहतनुरगौनी समसमयसमुद्भवश्च भक्तगिरः स्तम्भे च सम्भवस्ते पिशुनयति परेशताम् वरद तापत्रयी मयदवानलदह्यमानम् मुह्यन्तमन्तमवयन्तमनन्तनीव स्थातुम् प्रयातुमुपयातुमनीशमीश अस्तीश दृष्ट्यमृतवृष्टिभिराभजेथाः
नाना विरुद्ध विदिशासु दशासु चाहो वंदेर मनोरथ शतैर युगपत् विकृष्टः त्वत्पादयोरनुदित स्पृहयेशल सोहम न स्वस्ति हस्ति गिरिनाथ निशामयामि हई निर्भयोस्म्य विनयोस्मि अतस्त्वदंग्रौ लिप्सा मलब्धवति चेतसि दुर्विनीते दुष्कर्म वर्म परिकर्मितयेश सोहम अग्रे वरप्रद तव प्रलपामि किञ्चित् सव्याधिराधिरवितुष्टिरवि अनिष्टयोगः स्वाभीष्टभञ्जनममर्षगरोणिकर्षः कृन्तन्ति सन्ततमिमानि मनोमदीयम् हस्तीशनत्वदभिलाषनिधिप्रहाणिः विद्वेषमानमदरागविलोभमोहाद्याजान भूमिरहमत्र भवे निमज्जन् निर्द्वन्द्वनित्य निरवध्य महागुणं त्वाम् अस्तीशकश्रयितुमीक्षितुमीप्सितुं वा पुत्रादय कतममी मयि संस्थिते स्युः इत्यप्रतिक्रिय निरर्थकचिन्तनेन दूयेन तु स्वयमहं भवितास्मि कीदृक् इत्यस्ति हस्तिगिरिनाथ विमर्शलेशः सम्पाचलं बहुलदुःखमनर्थहेतुः अल्पीयैत्यपि विमृष्टिषु दृष्टदोषम् दुर्वासनाद्रढिमतः सुखमिन्द्रियोत्थम् हातुं न मे मतिरलं वरदाधिराज बुद्ध्वा च नो च भीताकरणैर्निषिद्धः संसेवनैस्त्वदपचारशतैरसह्यैः भक्तागसामपि शतैर्भवताप्यगण्यैः अस्तीशवाक्तनुमनोजनितैर्हतोऽस्मि त्वद्दास्यमस्य हि मम स्वरसप्रसक्तम् तच्चोरयन्नयमहं किल च स्खल प्राक् त्वं मामकीन इति मामभिमन्यसे स्म हस्तीश संशयथ नस्तमिमं विवादम् भोगायिमे विधि शिवादिपदं च किञ्च स्वात्मानुभूतिरिति या किल मुक्तिरुक्ता सर्वं तदूषजलजोषमहं जुषेय हस्त्यध्रिनाथ तव दास्य महारसज्ञः विषय विषधर व्रतव्याकुले जनन मरण नक्र चक्रास्पदे अगतिर शरणो भवाब्धौ लुटन् वरद शरणमित्यहं त्वां वृणे अकृत सुकृतक सुदुष्कृत्तरः शुभगुण लवलेश देशादिगः अशुभगुण परः सहस्रावृतो वरदमुरुदयं गतिं त्वां वृणे शरणवरणवागियं योधिता न भवति बत सा विधि पूर्विका इति यदि दयनीयता मय्यहो वरद तव भवेत् ततः प्राणिमि निरवधिषु कृतेषु चागस्वहो मतिरनुशयिनी यदि स्यात् ततः वरदि हि दयसे न संशेमहे निरनुशय धियो हताहै वयं शरणवरणवागियं याद्यमे वरद तदधिकं न किञ्चिन्मम सुलभमभिमथात्तदं साधनं तदयमवसरो दयायास्तव विषय विषयिनी स्पृहा भूयसि तव तु चरणयोर्न साल्पापि मे वरद ननुभरस्तवैव त्वयं यदुत तव पदस्पृहा जन्म मे इयमिह मतिरस्मदुज्जीवनो वरद तव खलु प्रसादादृते शरणमिति वचोऽपि मे नोदीयात् त्वमसि मयि ततः प्रसादोन्मुखः वरद एविह वस्तु वाञ्छाम्यहं तव चरणलभा विरोधस्ततः यदि न भवति तत्प्रदेहि प्रभो झटिति वितरपादमेवान्यता तदपि किमपि हन्त दुर्वासना शतविवशतया यदभ्यर्थये तदतुलदय सार्वसर्वप्रद प्रवितरवरद क्षमाम्भो निधे प्रियमितरदथापि वा यद्यथा वितरसि वरद प्रभो त्वं हि मे तदनुभवनमेव युक्तं तु मे त्वयि निहित भरोऽस्मि सोऽहं यतः यथासि यावानसि योऽसि यद्गुणः करीश यादृग्विभवो यदिङ्गितः तथाविधं त्वाहमभक्तदुर्ग्रहं प्रपत्तिवाचैव निरीक्षितुं वृणे अये दयालो वरद क्षमानिधे विशेषतो विश्वजनीन विश्वत हितज्ञ सर्वज्ञ समग्रशक्तिक प्रसह्य मां प्रापय दास्यमेव ते अये दयालो वरद क्षमानिधे
विशेषतो विश्वजनीन विश्वद हितज्ञ सर्वज्ञ समग्र शक्तिक प्रसह्य माम प्रापय दास्यमेव ते स्वकैर्गुणैः स्वैश्चरितैः स्ववेदनात् भजन्ति ये त्वां त्वयि भक्तितोऽथवा करीषतेषामपि तावकी दया तथा त्वकृत्सैव तु मे बलं मतं यदि त्वभक्तोऽप्यगुणोऽपि निष्क्रियः निरुद्यमो निष्कृत दुष्कृतो न च लभेयपादो वरदस्फुटास्ततः क्षमादयाद्यास्तव मङ्गला गुणाः विलोकनैर्विभ्रमणैरपि भ्रुवोः स्मितावृतैरिङ्गितमङ्गलैरपि प्रचोदितस्ते वरद प्रहृष्टधीः कदा विधास्ये वरिवस्यणं तव विविश्य विश्वेन्द्रियतर्षकर्षणीः मनस्थले नित्यनिखात निश्चलाः सुधाः सखीरस्ति पते सुशीतलाः गिरश्रवस्या शृणुयामता भगीः अशेष देशाखिल काल योगिनीष्वहं त्वस्था स्वखिलास्वनन्यधीः अशेष दासीकरतिस्तदा चरन् करीशवर्तेय सदा त्वदन्तिके इमं जनं हन्त कदाभिषेक्ष्यति त्वदक्षिणद्योर्भरदश्रमापः अकृत्रिमप्रेमरसप्रवाहज विसृत्वरीवीक्षण वीचि सन्ततिः सदातनत्वेऽपि तदातनत्ववत् नवीभवत्प्रेमरसप्रवाहया निषेवितं त्वां सततोत्कया श्रिया करीश पश्येम परःशतं समाः सदातनत्वेऽपि तदातनत्ववत् नवीभवत्प्रेमरसप्रवाहया निषेवितं त्वां सततोत्कया श्रिया करीश पश्येम परःशतं समाः समाहितैः साधु सनन्दनादिभिः सुदुर्लभं भक्तजनैरदुर्लभम् अचिन्त्यमत्यद्भुतमप्रतर्कणम् वरप्रदत्वत्पदमाप्नुयाम् कथम् समाहितैः साधु सनन्दनादिभिः सुदुर्लभं भक्तजनैरदुर्लभम् अचिन्त्यमत्यद्भुतमप्रतर्कणम् वरप्रदत्वत्पदमाप्नुयाम् कथम् रामानुजाङ्घ्रिशरणोऽस्मि कुलप्रदीपः त्वासीत् सया मुणमुने स च नाथ वंश्यः वंश्यः पराङ्कुशमुने स च सोऽपि देव्याः दासस्तवेति वरदास्मि तवेक्षणीयः रामानुजाङ्घ्रिशरणोऽस्मि कुलप्रदीपः त्वासीत् सया मुणमुने स च नाथ वंश्यः वंश्यः पराङ्कुशमुने स च सोऽपि देव्याः दासस्तवेति वरदास्मि तवेक्षणीयः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।